मत्प्रियाः विद्यार्थिनः छात्राः छात्रश्च अद्य भवतां समेषाम् EPG संस्कृतपाठशालायाम् अस्मत्पक्षतः भूयो भूयः अभिनन्दनम्। अद्याहं भवत्समक्षं भारतीयां मूर्तिकलाम् अधिकृत्य किञ्चित् वक्तुम् उत्सहे। भवन्तः सर्वे जानन्ति यत् अस्माकं राष्ट्रं प्राचीनकालादेव धर्मस्य प्रतिष्ठास्थानं वर्तते। अत्र तावत् वैदिकः धर्मः प्रतिष्ठापितो जातः, यस्य धर्मस्य शाखाः, यस्य धर्मस्य प्रसारश्च विश्वस्य विविधेषु भागेषु प्राचीनकाले एव सञ्जातः। इदानीमपि तेषु बहुषु राष्ट्रेषु भारतीयधर्मस्य सैव परिस्थितिः द्रष्टुं शक्यते। भारतीयानि मन्दिराणि, भगवतः विष्णोः मन्दिराणि, शिवस्य मन्दिराणि, महिषासुरमर्दिन्याः च मन्दिराणि इदानीमपि तावत् इण्डोनेशिया राष्ट्रे, वियत्नां राष्ट्रे, कम्बोडिया राष्ट्रे च द्रष्टुं शक्यन्ते। परन्तु भारते वर्षे तु विशेषरूपेण सनातनधर्मस्य प्रतिष्ठा प्राचीनकालतः एव वर्तते। तर्हि अस्माकं मन्दिराणि कीदृशानि वर्तन्ते, तेषां मन्दिराणां कीदृशं शिल्पं वर्तते, तेषु मन्दिरेषु विद्यमानाः मूर्तयः कथं निर्मीयन्ते स्म इति एतत् सर्वम् अभिलक्ष्य अहं स्वकीयं व्याख्यानम् अद्य भवत्समक्षं प्रस्तौमि। भारतीया मूर्तिकलापि यद्यपि स्थापत्यस्यैव अङ्गभूता तथापि तस्य विलक्षणमेव वैशिष्ट्यं वर्तते। वस्तुतः चित्रकला मूर्तिकलयोः न महदन्तरं वर्तते। उभयोः संविधानकं समानम् एव परिलक्ष्यते। निमित्तकारणम् अपि उभयोः तुल्यम् एव। क्वचित् चित्रकारः निमित्तं भवति, अन्यच्च मूर्तिकारः। उपादाने अस्ति कश्चित् भेदः। चित्रस्य उपादानं कर्गदं, कूर्चिका, वर्णादीनि भवन्ति, परन्तु मूर्तेः उपादानं शिला, टङ्किकादयश्च भवन्ति। रचनाप्रक्रिया अपि उभयोः तुल्या एव सन्दृश्यते। विष्णुधर्मोत्तरपुराणे तृतीयखण्डे चित्रसूत्रप्रकरणं महता विस्तरेण व्याख्यातं वर्तते। तस्मिन्नेव चित्रसूत्रविधाने प्रायेण स्थापत्य, मूर्ति, चित्र, संगीत, नृत्यादीनि सर्वाण्यपि कलाशास्त्राणि अन्तर्भूतानि जायन्ते। तत्रापि तावत् मूर्तिविज्ञानस्य सन्दर्भो महीयते, यतो हि मूर्तयः साक्षात् तत्तद्देवानां प्रतिरूपिकाः एव भवन्ति। मूर्तौ तादृशी एव श्रद्धा भवति यादृशी श्रद्धा भवति मूलदेवे। यतो हि मूर्तिः कस्यचिद् विशिष्टस्यैव देवस्य प्रतिबिम्बभूता भवति। अतएव उभयोः अपि तादात्म्यसम्बन्धो जायते। हनुमन्मूर्त्या हनुमान् एव गृह्यते, नान्यः कोऽपि देवः। गणपतिमूर्त्या गणपतिः एव गृह्यते, शिवलिङ्गेन शिवः एव गृह्यते। महिषासुरमर्दिन्याः मूर्त्या भगवती पराम्बा एव तावद् गृह्यते, न कापि अन्या देवी। एवं हि देवतायाः तद्विग्रहस्य च मध्ये भवत्येव विलक्षणं तादात्म्यं। तदेव मूर्तेः वैशिष्ट्यं भवति। तदुक्तं पुराणे चित्रसूत्रविधानेन देवतार्चां विनिर्मितां सुभूषां पूजयेद्विद्वान् तत्र सन्निहितो भवेत्। स्वाकारां लक्षणोपेतां यस्तां सम्पूजयेन्नरः स सर्वकामान् वाप्नोति नात्र कार्या विचारणा। विष्णुधर्मोत्तरे पुराणे महाराजं वज्रं प्रति भगवान् मार्कण्डेयः एवं ब्रवीति। अत्र तावत् चित्रसूत्रस्य माहात्म्यं प्रदर्शितं वर्तते। चित्रसूत्रम् एव प्रामाणिकं शास्त्रं स्थापत्यस्य, मूर्तिनिर्माणस्य, संगीतस्य, चित्रनिर्माणस्य वा। यो हि जनो लक्षणैर्हीनां मूर्तिं समर्चति तस्या
अनर्थाः नितरां विवर्धन्ते, परन्तु यो हि भक्त्या निष्ठया च तान् उपास्ते स भवति तत्कृपाभाजनम्। देवास्तावत् मानवापेक्षया परतर शक्ति संपन्नाः विलक्षणा लौकिक शक्तिमन्तः किंचिदपि कर्तुम् अकर्तुम् अन्यथा कर्तुं च समर्थाः भवन्ति। अतएव तेषां देवानाम् उपासनया मानवेन समीहितं प्राप्यते। तत्र तावत् मर्त्यलोक एव निदर्शनभूतः। किं सेवानिष्ठा वशीकृतः स्वामी सेवकं नानुगृह्णाति वस्त्रालङ्कारार्थादिकैः? किं सेवया सद्व्यवहारेण प्रीणितः पिता पुत्रे नानुरज्यति तदभिलाषं न पूरयति? तथैव समर्थाः देवाः अपि समाराधिताः मनोभिलषितानि मानवानां स्वभक्तानां सम्पादयन्त्येव। ततः एव प्रार्थयते वेदऋषिः स्वस्ति नः इन्द्रो वृधश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्योऽरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु शतमिन्नु शरदो अन्तिदेवाः यत्रा नश्चक्राजरसन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिखतायुर्गन्तोः। ततः एव विष्णुधर्मोत्तर पुराणेपि तादृशम् एव किञ्चित् निगदितं वर्तते। अथार्चां लक्षणैर्हीनां यस्तु पूजयते नरः तस्यानर्थाः विवर्धन्ते तस्मात् ताञ्च विवर्जयेत्। प्रासादकरणं पुण्यं देवार्चाकरणं तथा सुरार्चा पूजनं पुण्यं तत्र पुण्या नमस्क्रिया। धर्ममर्थं तथा कामं मोक्षं च यदुनन्दन प्रयच्छन्ति महाराज नराणामिह देवताः कामानिष्टान् प्रयच्छन्ति स्वर्गमत्यन्तमेव च तस्मात् सर्वप्रयत्नेन नृणां पूज्यादिवौकसः। इदानीं शास्त्राणां परस्परम् अनुस्यूतत्वं कथं भवति इत्यहं कथयितुम् उत्सहे। विश्वधर्मोत्तरपुराणे तु समेषां शास्त्राणां मिथस्सम्पृक्तिः उदाहृता वर्तते। तद्यथा छन्दोज्ञानम् आवश्यकं, छन्दोज्ञानेन पद्यगद्ययोः ज्ञानं भवति, पद्येन च संस्कृतप्राकृतापभ्रंश गीतं ज्ञायते, गीतज्ञानेन तु आतोदज्ञानं भवति, आतोदज्ञानेन नृत्यज्ञानं भवति, नृत्यज्ञानेन च चित्रसूत्रज्ञानं सम्भवति, चित्रसूत्रज्ञानेन चैव प्रतिमालक्षणं सुज्ञेयं सुग्राह्यं च भवति। एवं हि सर्वाण्येव शास्त्राणि तावत् अंतर्भावितानि वर्तन्ते, अंतःसंबद्धानि वर्तन्ते। तद्यथा विष्णुधर्मोत्तरपुराणे चित्रसूत्रं न जानाति यस्तु सम्यक् नराधिप प्रतिमालक्षणं वेत्तुं न शक्यं तेन कर्हिचित् विना तु नित्यशास्त्रेण चित्रसूत्रं सुदुर्विधं जगतो न क्रियाकार्या द्वयोरपि यतो नृप आतोद्यं यो न जानाति तस्य नृत्तं सुदुर्विधम् आतोद्येन विना नृत्तं विद्यते न कथंचन न गीतेन विना शक्यं ज्ञातुमातोद्यमप्युत गीतशास्त्रविधानज्ञः सर्वं वेत्ति यथाविधि। एवं ही सर्वाण्येव शास्त्राणि अंतःसंबद्धानि वर्तन्ते इति कथयति इति उपदिशति विष्णुधर्मोत्तरपुराणम्। इदानीं प्रतिमायाः त्रैविध्यं मया अत्र दीयते। प्रतिमायाः त्रैविध्यं कथं भवति? गुणान् आश्रित्य एव एकः एव परमेश्वरः त्रिविधो जायते इति आगमशास्त्रेषु व्याख्यातम् एव। तत्र परमेश्वरस्य राजसं रूपं ब्रह्मा, सात्विकं रूपं विष्णुः, तामसं रूपं च रुद्रः इति संबोध्यते। ये खलु मूलदेवाः विधिहरिहरपदवाच्याः तेषां तनुः प्रकृतिः इत्युच्यते। अथ च तेषाम् एव देवानां मूर्तयः विकृतिपदवाच्याः भवन्ति।
प्रकृतेर्विकृतिः तद्रूपान्तरम् एव। प्रश्नोऽयम् अत्र सम्भाव्यते यत् कस्मात् पुनः प्रकृतेर्विकृतिः उपकल्प्यते, कस्मात् पुनः देवानां मूर्तयो निर्मीयन्ते। तस्य उत्तरं तावत् दीयते पुराणकारेण। अलक्ष्यं तस्य तद्रूपं प्रकृतिर्या प्रकीर्तिता। यतो हि ब्रह्म विष्णु महेशानां किंच अन्येषामपि देवानां देवीनां च रूपम् अर्थात प्रकृतिः यद्वा तेषां वास्तविकं शरीरम् अलक्ष्यं भवति, अदृश्यं भवति, नयनाभ्यां द्रष्टुं शक्यं न भवति। अतएव अलक्ष्यत्वाच्चैव समर्चयितुं न कथमपि शक्यं भवति इति अतएव कारणात् तस्य अर्चा मूर्तिः विधीयते। प्रतिमा निर्माणस्य अत्यन्तमेव विश्वसनीयः तर्कसङ्गतश्च आधारो वर्तते। लोकेऽपि तावत् एवमेव दृश्यते। यः पुत्रः प्रत्यक्षं न भवति तस्य किमपि चित्रं गृहे सुरक्ष्यते। यतो हि चित्रं तस्य पुत्रस्य प्रतिनिधिभूतं भवति। तदुक्तं तावत् विष्णुधर्मोत्तरपुराणे। ब्राह्मी तु राजसी तस्य सर्वजीवप्रवर्तिनी सात्विकी वैष्णवी ज्ञेया संसार परिपालिनी प्रकृतिर्विकृतिर्तस्य रूपेण परमात्मनः अलक्ष्यं तस्य तद्रूपं प्रकृतिः सा प्रकीर्तिता साकारा विकृतिर्ज्ञेया तस्य सर्वजगत्स्मृतं पूजा ध्यानादिकं कर्तुं साकारस्यैव शक्यते। एवं ही प्रतिमा निर्माणाय किन्नु द्रव्यं भवेत् इत्यस्य प्रश्नस्यापि उत्तरं तत्र दीयते पुराणकारेण। अयमपि प्रश्नः अतीव महत्वपूर्णः वर्तते। तत्र पुराणकारः सप्तद्रव्याणि उपदिशति। तद्यथा सुवर्णरूप्यताम्राः स्युः दारुलेखापि शक्तितः चित्रञ्चेपि शिल्पदिष्टं द्रव्यमर्चासु सप्तधा सुवर्णं पुष्टिकृद्विद्यात् रजतं कीर्तिवर्धनं प्रजाभिवृद्धिजं ताम्रं शैलेयं पूजयावहम् आयुष्यं दारवं द्रव्यं लेखचित्रे धनावहे। रहस्यात्मकम् एव प्रतीयते व्याख्यानमिदं। सुवर्णमूर्तिः पोषणकरी, राजतमूर्तिः कीर्तिवर्धिनी, ताम्रमूर्तिः प्रजा वृद्धिकरी संततिवृद्धिकरी, शिलामूर्तिः पूजायोग्या, दारवी मूर्तिः आयुष्यकरी, लाक्षामूर्तिः चित्ररूपा मूर्तिश्चापि धनसम्पद्वर्धिन्यौ भवन्ति इति एतादृशं विवरणं प्राप्यते पुराणे। वस्तुतः श्रद्धेयमात्रं विवरणम् इदं। सुवर्णरजतमूर्तयस्तु महार्घत्वात् न तावत् दीर्घसंख्याः स्युः। यदि सन्त्यपि तर्हि प्रायेण न सार्वजनिकरूपेण प्रदर्श्यन्ते। ताम्रमूर्तयोऽपि देवालयेषु प्रायो नैव प्रतिष्ठिताः दृश्यन्ते, परन्तु सर्वत्रापि शिलामूर्तीनामेव तावत् प्राचुर्यं दृश्यते। इमाः मूर्तयः षोडशोपचारैः समर्चयितुं योग्याः भवन्ति। मूर्तीनां दुग्धस्नानं, दधिस्नानं, घृतस्नानं, मधुस्नानं, चन्दनरसस्नानं, भस्मस्नानं, शुद्धजलस्नानं च विधीयन्ते। अतएव स्नानदृष्ट्यापि शिलामूर्तयः एव युज्यन्ते। परन्तु दारवी मूर्तिः, लेखामूर्तिः, चित्रमयी मूर्तिर्वा विविधानि स्नानानि नार्हति विकृतिवशात्। अतएव तासां मूर्तीनां सर्वेपि उपचाराः पृथगेव विधीयन्ते। मूर्तयस्तु देवालये स्थाप्यन्ते, तत्रापि प्रधानदेवतायाः मूर्तिः गर्भगृहे प्रतिष्ठाप्यते। अन्येषां विग्रहाणां स्थापनाः यथोचित स्थानेषु विधीयन्ते। यथा द्वारपालास्तु प्रवेश निर्गमादिद्वारेषु एव तिष्ठन्ति। गर्भगृहेपि क्वचित् एकलैव मूर्तिः स्थाप्यते, क्वचित् च सपरिवारा। शिवमन्दिरेषु तु गर्भगृहे केवलं शिवलिङ्गम् एव राजते। यद्यपि तत्रापि लिङ्गाधारभूताः योनिः भगवत्याः पार्वत्याः प्रतीकभूतैव मन्यते, तथापि नारीविधा कापि पृथक् मूर्तिः तत्र न तिष्ठति। वैष्णवमन्दिरेषु प्रायेण
लक्ष्मीनारायणयोः सीतारामयोः राधाकृष्णयोश्च युगलप्रतिमा सहावस्थायिनी दृश्यते। शक्तिमन्दिरेष्वपि प्रायेण भगवत्याः दुर्गायाः एव प्रतिमा अद्वितीया तिष्ठति। एवमेव गणपतिमन्दिरेषु गजाननस्य, हनुमन्मन्दिरेषु च केवलम् आञ्जनेयस्य, सुब्रह्मण्यमन्दिरेषु च षडाननस्य मूर्तिः परिलक्ष्यते। इमाः मूर्तयः त्रिविधाः भवन्ति सञ्चारदृष्ट्या। तद्यथा चलामूर्तिः, अचलामूर्तिः, चलाचलामूर्तिः। अचलामूर्तिः सकृत प्रतिष्ठापिता नैव कदापि प्रतिष्ठापीठात् अपनीयते, पृथक् कर्तुं वा शक्यते। प्रख्यात पौराणिक मंदिरेषु विद्यमानाः मूर्तयः प्रायेण अचलाः एव वर्तन्ते। ताः स्थिररूपेण पीठे स्थापिताः वर्तन्ते। शृङ्गारादिकर्माणि केवलं तासां वस्त्राभूषण परिवर्तनं क्रियते, परन्तु मूर्तिस्तु स्वस्थाने एव नितरां तिष्ठति। द्वितीयकोटिका मूर्तिः चलामूर्तिः इति कथ्यते। इयं मूर्तिः पर्वोत्सवाद्यवसरेषु शिविकायां संस्थाप्य शोभायात्रायामपि नीयते, भक्तवृन्दानां मध्ये प्रदर्श्यते। कदाचित् दोलायां संस्थाप्य हिन्दोलन सुखेनापि तावत् सेव्यते। कदाचिच्च शिविकायां फलकोपरि वा संस्थाप्य सकौतुकं सविलासं चक्रवत् परिभ्रमद्भिः भक्तजनैः विहारसुखेनापि विनोद्यते। हिमाचलप्रदेशस्थ मन्दिरेषु तु प्रायेण मूर्तयः चलकोटिकाः एव वर्तन्ते, यतो हि तत्र विविधोत्सवेषु देवतानां सम्मेलनं जायते। सर्वेपि सामान्याः विशिष्टाश्च ग्रामग्रामटिकादेवाः शिविकारूढाः आनीयन्ते भक्तवृन्दैः। परस्परं मिलित्वा च स्वस्वस्थानम् उपावर्तन्ते। वस्तुतः एतादृश्यः एव मूर्तयः चलाचलकोटिकाः अपि भवन्ति। यावत् देवालये तिष्ठन्ति तावत् अचलाः, यदा च मन्दिरात् बहिर्नीयन्ते तदा चलाः वा जायन्ते। भारतीय प्रतिमा विज्ञाने इंडियन इकोनोग्राफी इति आंग्लभाषायां प्रतिमा विषयकं गूढ़ातिगूढ़ं ज्ञानं तिरोहितं वर्तते। भारतीय मंदिरेषु प्रतिमा विषयकाणि रहस्यान्यपि भूयस्त्वेन प्रचलितानि वर्तन्ते। तत्सर्वं श्रुत्वा कौतूहलाक्रान्तहृदयो भक्तजनः परं विस्मयम् उपयाति। क्वचित् मंदिरे भगवान् अनन्तशयनः विष्णुः स्वर्गगमनोत्सुको यथा कथंचित् अवरुद्धः, क्वचित् जललिंगं शिवस्य निरन्तरमेव जलमग्नं तिष्ठति यथा तिरुच्यां जम्बुकेश्वर मंदिरे, क्वचित् भीमाकाली मंदिरे, रामपुर सराहन मंदिरे, महाराजस्य वीरभद्रस्य पैतृके देवालये भगवती भीमाकाली श्रृंखलाबद्धा तिष्ठति पलायनम् आशंक्य। एवमेव प्रतिमंदिरं विलसति कापि विस्मयावहा किंवदंती रहस्यं वा, परंतु सा किंवदंती क्वचित् परम श्रद्धेयं सत्यमपि वहति। यथा हि हिमाचल प्रदेशस्य ज्वालादेवी मंदिरे, अत्र मंदिरस्य गर्भगृहे भित्तौ कुंडे च प्रायशः 14 ज्वालाः अनादिकालादेव ज्वलन्त्यः तिष्ठन्ति। आंग्लाधिकारिणोपि ज्वालासमूहं रासायनिकवातं गैस इति आंग्लभाषायां मत्वा पार्श्ववर्ती पर्वतक्षेत्रे अनेकत्र समुत्खननं कारितं कृतवन्तो वा, तस्यापि अवशेषाः यत्र तत्र दृश्यन्ते अद्यापि। परन्तु आश्चर्यमिदं यन्मन्दिरं विहाय क्वचिदपि अन्यत्र ज्वलनशीलोऽसौ वायुर्नोवाप्तः। तेनापि लोकाः श्रद्धाभिभूतमनसः सञ्जाताः भगवत्याः पार्वत्याः अस्तित्वे। एवमेव तंजावूरस्थ बृहदीश्वर मंदिर विषयेपि अनेकाः जनश्रुतयः रहस्यमय्यः प्रचलिताः वर्तन्ते। तद्विषयेपि मया चोलांचल दर्शन नाम्नि स्वोपज्ञे पृथक् ग्रन्थे सविस्तरं समीक्षितं वर्तते। हिमाचल प्रदेशेऽद्यापि ज्वालादेव्याः ज्योतिंषि नयनेश्वरी प्रांगणे समायान्ति। तदा नयनेश्वरी मंदिर प्रांगणस्थ वृक्षस्य पत्रे पत्रे ज्योतिः प्रत्यक्षं
दृश्यते भक्तजनैः। संस्कृत काव्य वाङ्मये देवस्वरूपम्। इदानीं यावत् मूर्तीनां यत् संविधानकं भवति, मूर्तीनां यत् शिल्पं भवति, तत् शिल्पम् एव मया व्याख्यातं। परन्तु देवानां याः मूर्तयः संस्कृत साहित्ये संस्कृत कवितायां वर्णिताः वर्तन्ते, तासामपि चित्रणम् इदानीं प्रस्तौमि। देवानां मूर्तयः आगम विधानानुसारेणैव निर्मीयन्ते स्म। निगमागम शब्दौ स्मृति पुराण शब्दाविव युग्मतां भजते अंतः संबद्धत्वात्। निगमास्तावद् वेदाः ऋग्यजुस्सामाथर्वणाः ज्ञान रूपमिदं देव माहात्म्य वर्णन परमिदं वाङ्मयम्। आगम शब्दः पुनः कर्मकांड सूचकः। तासां त्रिदेवीनां देव समूहानां वा कीदृशं स्वरूपं, कानि तेषाम् आयुधानि, कानि आभूषणानि, कानि भक्ष्याणि, कानि वा वाहनानि इति सर्वम् एतत् तत्तदागमेष्वेव निरूपितं वर्तते। अथ च प्रत्येकं देवतायाः विशिष्टा पूजन पद्धतिरपि तदागमे एव वर्णिता संदृश्यते। शनैः शनैः आगमानां विकासो जातः। विदुषां भूपानां भक्तानां च संख्याधिक्रमेण इमे आगमाः अपि मिथः प्रतिस्पर्धमानाः आकाशविस्तृताः जटिलाश्च संजाताः। तदुपदिष्टम् एव पूजा पद्धतेः विस्तारं दृष्ट्वैव मूर्छा इव संजायते। का कथा पुनः तस्यानुष्ठानस्य। भारतवर्षे अद्य सर्वप्रमुखतया शैवागमः, शाक्तागमः, वैष्णवागमश्चेति त्रयः काष्ठारूढाः दृश्यन्ते। परन्तु भारतस्य विशिष्टक्षेत्रेषु महीयन्ते अन्येपि आगमाः केचन, यथा द्रविडेषु स्कन्दागमः, सुब्रह्मण्य मुरुगन नाम्ना ख्यातः, क्वचित् नृसिंहागमः, क्वचित् आञ्जनेयागमः, क्वचित् भैरवागमः, क्वचित् वीरशैवागमः। एकस्मिन्नेव शाक्तागमे कालान्तरे दशमिताः आगमाः समुत्पन्नाः। विभिन्नागमेषु दीक्षिताः कवयोऽपि स्वाभीष्टदेवविषये ललितललितानि स्तोत्राणि रचयामासुः। तत्तद्देवविषयकाणां कीलकानां, अर्गलानां, कुञ्जिकानां, क्षमापनस्तोत्राणां चापि रचना जाता। अनया स्तोत्रात्मक कवितयापि देवानां देवमूर्तीनां स्वरूपं सुस्पष्टं जायते। यतो हि स्तोत्रकाव्यमिदं मंदिर प्रतिष्ठित मूर्ति विशेषम अभिलक्ष्य इव कविना प्रणीतं वर्तते। महाकवि आदिशंकराचार्यः सौंदर्यलहर्यां यां शिवप्रियां स्तौति सा अद्यापि विराजते श्रीरंगक्षेत्रस्थिते अखिलांडेश्वरी मंदिरे। प्राक् तस्याः ताटङ्कदीप्तिवशात् मुखमण्डलमपि जगदम्बिकायाः लक्षितुम् अशक्यम् आसीत्। परन्तु पश्चात् भक्तजनैः सम्प्रार्थितः आदिशंकरः एव तंत्रविधिना सा दीप्तिः किञ्चित् अधरीकृता, येन सा दुर्निरीक्षा मूर्तिः इदानीं भक्तजनैः अवलोकयितुं शक्यते। एवमेव याम् अन्नपूर्णेश्वरीं शंकराचार्यः स्वकीये स्तोत्रे स्तौति सापि तावत् शृंगेरी क्षेत्रे अद्यापि विलसति। अतएव प्रत्यक्षदृष्टदेवमूर्तिवर्णनैः तत्तद्देवानां स्वरूपं सुस्पष्टं जायते। प्रथमं तावत् सा मूर्तिः कालमेघसदृशी कृष्णा अर्थात महाकाली वर्तते। द्वितीयं वैशिष्ट्यं सा अरिकुलभयदा वर्तते। तृतीयं वैशिष्ट्यं तस्याः मौलौ शेखरे कबरीबन्धे वा चंद्रलेखा निबद्धा संदृश्यते। चतुर्थं तावत् चतुर्भिः करैः सा क्रमेण शंखं चक्रं कृपाणं त्रिशिखम् अर्थात त्रिशूलं च धारयन्ती परिलक्ष्यते। पंचमं वैशिष्ट्यं सा मूर्तिः त्रिनेत्रा त्रिनयना वर्तते। षष्ठं वैशिष्ट्यं सा मूर्तिः सिंहस्कन्धादिरूढ़ा वर्तते। सप्तमं वैशिष्ट्यं सा मूर्तिः त्रिभुवनमखिलं स्वतेजसा पूरयन्तीव भाति। अष्टमं वैशिष्ट्यं सा मूर्तिः त्रिदशैः अर्थात देवैः परिवृता वर्तते। नवमं वैशिष्ट्यं सा मूर्तिः सिद्धिकामैः भक्तजनैः
ऋषिभिः महर्षिभिश्च सेविता वर्तते। इदं विवरणम् अवलम्ब्य कोऽपि मूर्तिकारः अनायासम् एव भगवत्याः दुर्गायाः विग्रहं घटयितुं क्षमो भवेत्। एवमेव छिन्नमस्तायाः विलक्षणमेव रूपं। सा स्वकीयं छिन्नमस्तकं स्वेनैव करेण अवलम्ब्य वामेन सखड्गेन च दक्षिणकरेण शत्रून् निहन्ति। सम्प्रति विष्णुमूर्तिप्रसङ्गः। विष्णुस्तु सर्वत्रापि चतुर्भुजः एव। तद्वर्णनम् उपलभ्यते। तद्यथा सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम्। अत्र तावत् द्विभुजस्यैव विष्णोः चित्रणं वर्तते। तस्य एकस्मिन् हस्ते शङ्खम् अपरस्मिंश्च सुदर्शनचक्रं वर्तते। शिरसि किरीटं श्रवणयोश्च कुण्डले वर्तन्ते। पीताम्बरं धारयति सः। तस्य नेत्रे कमलपुष्पसदृशे, तस्य वक्षसि राजते कौस्तुभमणिग्रथितो हारः। यत्र चतुर्भुज विष्णोः चित्रणं तत्र तद्हस्तेषु शङ्खचक्रगदापद्मानि भवन्ति। रामस्य चित्रणे तूणीरशरासनयोः अनिवार्यत्वं वर्तते। कृष्णस्य चापि रूपाङ्कने मयूरपिच्छमुकुटस्य वंशीवादनस्य वनमालायाश्चापि अनिवार्यत्वम् अपेक्षन्ते। तद्यथा नीलाम्बुजश्यामलकोमलाङ्गं सीतासमारोपितवामभागं पाणौ महासायकचारुचापं नमामि रामं रघुवंशनाथं। तथैव वंशीविभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। यथा वा नंदनंदन विग्रहं प्रस्तौति स्वयमेव भगवान कृष्णद्वैपायनो व्यासः श्रीमद्भागवत महापुराणे यथा नटवर बपुः गीतकीर्तिः मुकुंदो वृन्दारण्यं प्राविशत्। अत्र तावत् कुमारावस्थस्य कृष्णस्य अद्भुतमेव चित्रं प्रस्तूयते पुराणकारेण। तद्यथा शिरसि मयूरपिच्छः, शरीरे च पीताम्बरं, बिम्बफलाधरोष्ठत्वम्, अरविन्दनेत्रत्वं, पूर्णेन्दुसुन्दराननत्वम् एभिरेव विशेषैः कृष्णस्य मूर्तिरपि विधातुं शक्यते। भगवतः आञ्जनेयस्यापि अनन्यत्रोपलभ्यान्येव तावद्वैशिष्ट्यानि वर्तन्ते। तत्र तावत् प्रमुखतमं वैशिष्ट्यं तस्य लाङ्गूलसम्बलितं वानररूपं। तद्यथा सव्येनैव गदां वहन्नरिकुलध्वंसैकदीक्षाव्रतां द्रोणाख्यं च गिरिं विशल्यकर्णीयुक्तं तदन्येन च लाङ्गूलोच्छलनैः रयैश्च वपुषो दन्त्यैः कीटन्निश्वनैः श्रीरामेत्यजपाजपैस्तरलयन् पात्वाञ्जनेयः सनः। अत्र तावत् दक्षिणकरेण गदावहनं, वामकरेण वामहस्तेन द्रोणगिरिवहनं, लाङ्गूलस्य समुच्छलनं, शरीरस्य वायुवेगः, दन्तानां किटकिटारावः, मुखेन च श्रीरामशब्दस्य अनवरतम् उच्चारणम् इति षड्वैशिष्ट्यानि निरूपितानि वर्तन्ते कविना। तैरेव भगवतः हनुमतः मूर्तिः निर्मातुं शक्यते अतीव सरलया केनचित् तावत् मूर्तिकारेण टाङ्किकेन। ततश्च अन्ते निरूप्यते मया गणपतिसन्दर्भः। हनुमान् इव गणपतिरपि गजशीर्षत्वादेव विशिष्टामेव आकृतिं भजते। तस्य वाहनमपि मूषिकः एव। भोजनादिवस्तून्यपि विशिष्ट्यान्येव व्यतिरिक्तानि वर्तन्ते अन्येभ्यः देवेभ्यः। तद्यथा गजाननं भूतगणादिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। अत्र तावत् गजाननत्वं, कपित्थजम्बूभक्षणत्वं, भूतगणादिसेवितत्वम् इति अनेके विशेषाः वर्तन्ते गणपतेः। गणपतेः एकदन्ततापि प्रसिद्धा एव। तस्य लम्बोदरत्वं
तुंदिलत्वं वापि प्रख्यातम् एव वर्तते। तस्य युद्धमुद्रा नृत्यमुद्रा चापि महीयेते। द्वाभ्यां मुद्राभ्यां मूर्तितः गणपतिः विशिष्टः एव संलक्ष्यते। वस्तुतः मूर्तिरचनायां मूर्तिकारस्य स्वारस्यम् एव प्रभवति। सः कया दृष्ट्या देवविशेषं पश्यति इति महत्वपूर्णं। ततश्च देशविशेषस्य मूर्तिरचना शैली अपि मूर्तिं विशिष्टां विदधाति। मत्प्रियाः विद्यार्थिनः, अनेन प्रकारेण मया मूर्तिविषयकं विज्ञानं, मूर्तिविषयकं ज्ञानं भवद्भ्यः तावत् वितीर्णं वर्तते। अनेन व्याख्यानेन निश्चप्रचं मूर्तिनिर्माणविषयकं यत् विज्ञानम् आसीत् अस्माकं राष्ट्रे, तद् विज्ञानं भवतां मनस्सु, भवतां बुद्धिषु इदानीं प्रकाशितं वर्तते। मूर्तिविज्ञानस्य इदमेव तावद् वैशिष्ट्यं वर्तते यत् ये देवाः प्रत्यक्षम् अवलोकयितुं न शक्यन्ते, ये देवाः सर्वथा अदृश्याः वर्तन्ते अस्माकं जीवने, तेषां पूजनार्थं तेषां रूपस्य वस्तुतः आवश्यकता भवति। यावत् कोऽपि आकारः न परिलक्ष्यते, यावत् कोऽपि आकारः न समवाप्यते, तावत् तस्य आकारस्य पूजा केन प्रकारेण क्रियेत इति कृत्वैव तावत् तेषां अलक्षाणां देवानां मूर्तयः घटिताः जायन्ते। मूर्तिरचनायाः इदमेव तावद् वैशिष्ट्यं भवति। यथा कोऽपि कुटुम्बी यः खलु नितराम् अस्मद्गृहे न निवसति, क्वचित् बहिस्थः वर्तते, तर्हि तस्य कुटुम्बिनः पुत्रस्य पितुः मातुः वा चित्रम् अस्माभिः निर्मीयते, तस्य प्रतिरूपम् अस्माभिः संरक्ष्यते। तेनैव प्रकारेण तत्तद्देवानां मूर्तयः अपि विघटय्य मंदिरेषु स्थाप्यन्ते। यथा तेषाम् उपचारः, तेषां पूजनं, तेषां समर्चनं जायेत। अनेन प्रकारेण मूर्तिपूजायाः ये खलु विरोधिनः सन्ति, ते तावत् अज्ञाः एव प्रतीयन्ते। यतोहि मूर्तिं विना पूजा श्रद्धा प्रदर्शनं न संभवति। मन्ये अनेन मदीयेन व्याख्यानेन तानि सर्वाण्येव तावत् मूर्तिविषयाणि रहस्यानि इदानीं स्पष्टानि जातानि वर्तन्ते। अहं विश्वसिमि यत् अनेन व्याख्यानेन भवतां समेषां लाभः सञ्जातः। भवद्भिः सर्वैः सावधानमनसा मदीयं व्याख्यानं श्रुतम्। एतत् कृते अस्मत्पक्षतः भवतां कृते अनेके आशीर्वादाः मया वितीर्यन्ते। धन्यवादाश्च।